सौम्यवासरायुक्तायां राजाराष्ट्र अभिवर्धड्डं लोकक्षेमाभिवर्धड्डं अस्य यजमानस्य गोत्रस्य नामधेयस्य पत्नी समेतस्य पुत्रस्य सपुत्रकस्य सबान्धकस्य क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवर्धड्डं सकल कार्य अनुकूल सिद्ध्यर्थं श्री अल्वेल मंगा समेत श्रीनिवास स्वामिनः कल्याणोत्सव आचार्यमुखेन अद्य करिष्ये। गोविंद लक्ष्मी रमण गोविंद। ఓం నమో భగవత్యై కమలోద్భవాయై నమో నమః. శుభోదయం. శుభాన్ని అందించేటువంటి శ్రీ శోభకృనామ సంవత్సరం, ఉత్తరాయణం, శిశిర ఋతు, ఫాల్గుణ మాసంలో చక్కగా కృష్ణపక్షంతో కూడినటువంటి తిథి, తదియా తిథిపూర్వకంగా సాగుతున్నటువంటి బుధవారం, సౌమ్యవారం నాడు అదిగో అందమైనటువంటి చానగా తిరుచానగా తాను ఉన్నటువంటి ఊరు తన పేరుతోనే తిరుచానూరుగా సుప్రసిద్ధమైన క్షేత్రంలో ఆవిర్భవించినటువంటి మంత్రమూర్తి పద్మావతీదేవి తమ యొక్క నిత్య తిరు కళ్యాణోత్సవాన్ని గర్భాలయం సమీపంలోని తిరు కళ్యాణ మండపంలో నిర్వహించుకుంటూ అదిగో అద్భుతమైనటువంటి అత్యంత సుందరమైనటువంటి కనకాంబర పుష్ప కిరీట విశేషంతో రాజిల్లుతూ అద్భుతమైనటువంటి తన యొక్క చిరునవ్వులతో మంత్రముగ్ధయై ముగ్ధ మనోహర రూపంతో సమస్తమైన భక్తులను మాతృవాత్సల్యపూర్వకంగా అనుగ్రహిస్తూ పాంచరాత్ర ఆగమ విధానం స్వయంగా భగవానుని యొక్క హృదయం నుంచి ఆవిర్భవింపజేసి కపింజలాది మహర్షుల ద్వారా ప్రాచుర్యాన్ని సంతరించుకున్నటువంటి పాంచరాత్ర ఆగమ విశేషంతో చక్కని కళ్యాణాన్ని నిర్వహించుకుంటుండగా అదిగో కైంకర్యపరులు జయాసూత్రవతి సమేతంగా చక్కనైనటువంటి ఆ కళ్యాణ ఉత్సవ విశేషాన్ని శుభారంభంగా ఆరంభిస్తూ ఉన్నారు. అమ్మా, క్షీరాంభోరాశిసారైః ప్రభవతి రుచిరైః యత్స్వరూపే ప్రదీపే శేషాన్యేషాం రుజీషాన్యజనిషత్స అజనిషతః సుధా కల్పదేవాంగనాద్యాః యస్యా సింహాసనస్య ప్రవిలసతి సదా తోరణం వైజయంతి సేయం శ్రీ వెంకటాద్రి ప్రభువర మహిషీ భాతు పద్మావతీ శ్రీ. అత్యంత సౌందర్యవతి అయినటువంటి మా పద్మావతమ్మ, మా పద్మావతీ దేవి యొక్క శ్రీహి ఐశ్వర్యం అద్భుతమైనటువంటి విశేషమైన నేపథ్యంతో ఆరంభమైంది. ఏ దివ్యమూర్తి యొక్క ఆవిర్భావం సాక్షాత్ పాల సముద్రం యొక్క సారం చేత ఎవరైతే ఎవరి దివ్యమైన స్వరూపం ఏర్పడిందో సమస్తమైనటువంటి దేవతా స్వరూపాలకంతా కూడా ఆధారభూతమైనటువంటి అమృత ఆవిర్భావ సమయంలో స్వయంగా ఆవిర్భవించి దేవతా యువతులందరి చేత నిరంతరం ఎవరు కీర్తించబడుతూ ఆరాధించబడుతూ అనుసరించబడుతున్నారు, ఏ దేవదేవుని యొక్క దివ్యమైన వక్షస్థల సింహాసనం అనేటువంటి దాని యందు చాలా గొప్పగా ప్రకాశవంతంగా ఉంటున్నారో, ఆమె యొక్క ఐశ్వర్యానికి వైజయంతి మాల అద్భుతమైనటువంటి తోరణంగా ప్రకాశిస్తూ ఉందో అటువంటి శ్రీహి, ఆ శ్రీ మహాలక్ష్మి యొక్క ఐశ్వర్యం నిరంతరం ప్రకాశిస్తూ మమ్ములను అనుగ్రహించుగాక. అమ్మా, మీకు నమస్వాంజలులు. వెంకటాద్రి ప్రభువర మహిషి మీకు జ్యోతలు అంటూ సమస్తమైనటువంటి భక్తులు కూడా ఆ మాతృమూర్తిని కీర్తిస్తూ ఉండగా, అదిగో సమస్తమైన ఉపచార విశేషాల చేత మహర్షుల చేత నిరంతరం కీర్తించబడుతున్నటువంటి దివ్యమూర్తి స్వర్ణ సింహాసనస్థయై అన్ని విధాలైనటువంటి ఆభరణ విశేషాల చేత అత్యద్భుతమైన పుష్ప పరిమళాదుల చేత ఎంతో గొప్పవైనటువంటి గంధాది పరిమళాలతో స్వీకరిస్తున్నారు కళ్యాణం. గోవింద. శుక్రేణ దేవదీద్యత్ అగ్నే క్రత్వా క్రతో గుమ్రను యత్తే పవిత్రమర్చిషి అగ్నే వితతమంతరా బ్రహ్మతేన పునీమహే ఉభాభ్యాం దేవ సవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునతి దేవ్యాగాత్ యస్యై బహ్వీస్తనువో వీతపృష్ఠాః తయా మదంతః సధమాద్యేషు వయగ్గుస్యామపతయోరయీణాం వైశ్వానరో రశ్మిభిర్మా పునాతు వాతః ప్రాణేనే శిరోమయో భూః ద్యావా పృథివీ పయసా పయోభిः ఋతావరీ యజ్ఞియే మా పునీతాం బృహద్భిः సవితస్త్రిభిः వరిశిష్ఠైర్దేవమన్మభిः అగ్నే దక్షైః పునాహిమా येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगुं रसं सर्वगुं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगुं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। Bye. वीर्यकाम इति वीर्यकामः स्यात्। तम् एतया सर्वपृष्ठयेति सर्वपृष्ठया याजयेत्। एव देवताः स्वेन भागधेयेनेति भागधेयेन उपेति। ताः एव अस्मिन् इन्द्रियं वीर्यं दधति यत् इन्द्राय राथन्तरायेति राथन्तराय निहीतपति यत् एव अग्नेः तत् एव अवेति रुन्धे यत् इन्द्राय बार्हताय यत् एव इन्द्रस्य तेजः तत् एव अवेति रुन्धे यत् इन्द्राय वैरूपाय यत् एव सवितुः तेजः तत् एव अवेति रुन्धे यत् इन्द्राय वैराजाय यत् एव धातुः तेजः तत् एव अवेति रुन्धे यत् इन्द्राय शाक्वराय यत् एव मरुतां तेजः तत् एव अवेति रुन्धे यत् इन्द्राय रैवताय यत् एव बृहस्पतेः तेजः तत् एव अवेति रुन्धे। एतावन्ति वै तेजागुंसीतानि एव अवेति रुन्धे उत्तानेष्विद्युत्तानेषु कपालेषु अधीति श्रयते। अयातयामत्वायेत्ययातयामा त्वाय द्वादशकपाल इति द्वादशकपालः पुरोडाशः भवति वैश्वदेवत्वायेति वैश्वदेव त्वाय समन्तमिति सम् अन्तं पर्यवद्यतीति परि अवद्यति समन्तमिति सम् अन्तम् एव इन्द्रियं वीर्यं यजमाने दधाति व्यत्यासमिति वि अत्यासम् अन्विति आह अनिर्दाहायेत्यनिः दाहाय अश्वः ऋषभः वृष्णिः भक्तः सा दक्षिणा वृषत्वायेति वृषत्वाय एतया एव यजेत अभिशस्यमान इत्यभिशस्यमानः एताः छा इत् वै अस्या देवताः अन्नम् अदन्ति अदन्ति उ एव अस्या मनुष्याः रजसः वै कौणेयः क्रतुजितमिति क्रतुजितं जानकीं चक्षुर्वन्यमिति चक्षुः वन्यम् अयात् तस्मै एताम् इष्टिं निरति अवपत् अग्नये भ्राजस्वते पुरोडाशम् अष्टाकपालमित्यष्टाकपालम् सौर्यं शरम् अग्नये भ्राजस्वते पुरोडाशम् अष्टाकपालमित्यष्टाकपालम् तया एव अस्मिन् चक्षुः अदधात् यः चक्षुष्काम इति चक्षुः कामः स्यात् तस्मै एताम् इष्टिं निरति वपेत् अग्नये भ्राजस्वते पुरोडाशम् अष्टाकपालमित्यष्टाकपालम् सौर्यं चरुरम् अग्नये भ्राजस्वते पुरोडाशम् अष्टाकपालमित्यष्टाकपालम् अग्नेः वै चक्षुषा मनुष्याः पश्यन्ति सूर्यस्य देवाः अग्निं च एव सूर्यं च स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मिन् चक्षुः धत्तः चक्षुष्मान् एव भवति यत् आग्नेयौ भवतः चक्षुषि इति एव अस्मिन् तत् प्रतीति दधाति यत् सौर्यः नासिकां तेन अभितः सौर्यम् आग्नेयौ भवतः तस्मात् अभितः नासिकां चक्षुषि इति तस्मात् नासिकया चक्षुषि इति विधृते इति विधृते समानी इति याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः समाना हि चक्षुः समृद्ध्या इति वृद्ध्यै उदिति ऊत्यं जातवेदसमिति जाता वेदसं सप्त वा आहरितः रथे वहन्ति देवासूर्याशोचिष्केशमिति चित्रं देवानाम् उदिति अगात् अनेकम् इति पिण्डान् प्रेति यच्छति चक्षुः एव अस्मै प्रेति यच्छति यत् एव तस्य तत् ध्रुवः असि ध्रुवः अहम्। स जातेष्विति सा जातेषु भूयासं धीरः वेत्ता वसुविदिति वसुविद् ध्रुवः असि ध्रुवः अहं स जातेष्विति सा जातेषु भूयासम् उग्रः वेत्ता वसुविदिति वसुविद् ध्रुवः असि ध्रुवः अहं स जातेष्विति सा जातेषु भूयासम् अभिभूरित्यभिभूः चेत्ता वसुविदिति वसुविद् आमनमित्यामनम् असि आमनस्येत्या मनस्या देवाः ये स जाता इति सा जाताः कुमाराः समनस इति सा मनसः तान् अहं कामये हृदा ते मां कामयन्तां हृदा तान् मे आमनस इत्या मनसः कृधि स्वाहा आमनमित्या मनम् असि आमनस्येत्या मनस्या देवाः याः स्त्रियः समनस इति सा मनसः ताः अहं कामये हृदा ताः मां कामयन्तां हृदा ताः कामयन्तां हृदा ताः मे आमनस इत्या मनसः कृधि स्वाहा वैश्वदेवीमिति वैश्वदेवी साङ्ग्रहणीमिति साङ्ग्रहणीं निरति वपेते ग्रामकाम इति ग्राम कामः वैश्वदेवा इति वैश्वदेवाः वै स जाता इति सा जाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागाधेयेन उपेति धावति ते एव अस्मै स जातानि सा जातान् प्रेति यच्छन्ति ग्रामी एव भवति साङ्ग्रहणीति सां ग्रहणी भवति मनोग्रहणमिति मनः ग्रहणं वै सङ्ग्रहणमिति सङ्ग्रहणं मनः एव स जातानामिति सा जातानां गृह्णाति ध्रुवः असि ध्रुवः अहं स जातेष्विति सा जातेषु भूयासम् इति परिधीनिति परिधीन् परेते दधाते आशिषमित्या आशिषम् एव एताम् एति शास्ते अथो इति एतत् एव सर्वं स जातेष्विति सा जातेषु अधीति भवति यस्य एवं विदुषः एते परिधय इति परिधयः परिधीयन्त इति परिधीयन्ते धीयन्ते आमनमित्या मनम् असि आमनस्येत्या मनस्या देवाः इति तिस्रः आहुतेरित्याहुतेः जुहोति एतावन्तः वै स जाता इति सा जाताः ये महान्तः ये क्षुल्लकाः याः स्त्रियः तान् एवावेति रुन्धे एते एनम् अवरुद्धा इत्यवरुद्धाः रुद्धाः उपेति तिष्ठन्ते यत् नवम् ऐत् नवनीतमिति नवनीतम् अभवत् यत् असर्पत् तत् सर्पिः अभवत् यत् अध्रियत तत् घृतम् अभवत् अश्विनोः प्राण इति प्राणः असि तस्य ते दत्तां ययोः प्राण इति प्राणः असि स्वाहा इन्द्रस्य प्राण इति प्राणः असि तस्य ते ददातु यस्य प्राण इति प्राणः असि स्वाहा मित्रावरुणयोरिति मित्रा वरुणयोः प्राण इति प्राणः असि तस्य ते दत्तां ययोः प्राण इति प्राणः असि स्वाहा विश्वेषां देवानां प्राण इति प्राणः असि तस्य ते ददतु येषां प्राण इति प्राणः असि स्वाहा घृतस्य धारा अमृतस्य पन्थाम् इन्द्रेण दत्तां प्रयतामिति प्रयतां मरुद्भिरिति मरुद्भिः तत् त्वा विष्णुः परीति अपश्यत् तत् त्वा इडा गवि ऐरयत् पावमानेन त्वा स्तोमेन गायत्रस्य वर्तन्या उपागुंशोरित्युपागुंशोः वीर्येण देवः त्वा उदिति उदिति सजतो जीवातवे जीवनस्यायै बृहद्रथं। रथन्तरयोरिति बृहत् रथन्तरयोः त्वा स्तोमेन तृष्टुभः वर्तन्या रुद्रस्य वीर्येण देवः देवः त्वा सविता उदिते सृजतो जीवातवे जीवनस्यायै अग्नेः त्वा मात्रया जगत्यै वर्तन्या आग्रयणस्य वीर्येण देवः देवः त्वा सविता उदिते सृजतो जीवातवे जीवनस्यायै इमाम् अग्ने आयुषे वर्चसे कृधि प्रियं रेतः वरुणा सोमा राजन् माता इव अस्मै अदिते शर्म यच्छ विश्वे देवाः जरदष्टिरिति जरत् अष्टिः यथा असत् अग्निः आयुष्मान् सह वनस्पतिभिरिति वनस्पतिभिः आयुष्मान् तेन त्वा आयुषा आयुष्मन्दम् करोमि सोमः आयुष्मान् सह ओषधिभिरित्योषधिभिः यज्ञः आयुष्मान् सह दक्षिणाभिः ब्रह्म आयुष्मत् तद् ब्राह्मणैः आयुष्मत् देवाः आयुष्मन्तः ते अमृतेन पितरः आयुष्मन्तः ते स्वधयेति स्वधया आयुष्मन्तः तेन त्वा आयुषा आयुष्मन्तं करोमि अग्निं वै एतस्य शरीरं गच्छति सोमं रसः वरुणः एनं वरुणपाशेनेति वरुणपाशेन गृह्णाति सरस्वतीं वाग् अग्ना विष्णु इत्यग्ना विष्णु आत्मा यस्य ज्योग् आमयति यः ज्योगामयावीति ज्योग् आमयावी स्यात् यः यः वा आकामयेत सर्वम् आयुः या अम् इति तस्मै एताम् इष्टिं निरतिवपेत् आग्नेयम् अष्टाकपालमित्यष्टाकपालम् सौम्यं शरुं वारुणं दशकपालमिति दशकपालम् सारस्वतं शरम् आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालम् अग्नेः एव अस्य शरीरं निष्क्रीणाति क्रीणाति सोमात् रसं वारुणेन वरुणेन एव एनं वरुणपाशादिति वरुणपाशात् मुञ्चति सारस्वतेन वाचं दधाति अग्निः सर्वाः देवताः विष्णुः यज्ञः देवताभिः च एव एनं यज्ञेन च विभजति उतायति हिताधुरितीतासुः भवति जीवति एव यत् नवम् एतत् तत् नवनीतमिति नवनीतम् अभवत् इति आज्यम् अवेति ईक्षते रूपम् एव अस्य एतत् महिमानं व्याचष्ट इति वि आचष्टे अश्विनोः प्राण इति प्राणः असि इति आह अश्विनौ वै देवानां भिषजौ ताभ्याम् एव अस्मै भेषजं करोति इन्द्रस्य प्राण इति प्राणः असि इति आह इन्द्रियम् एव अस्मिन् एतेन दधाति मित्रावरुणयोरिति मित्रावरुणयोः प्राण इति प्राणः असि इति आह प्राणापानामिति प्राणापानौ एव अस्मिन् एतेन दधाति विश्वेषां देवानां प्राण इति प्राणः असि इति आह वीर्यम् एव अस्मिन् एतेन दधाति घृतस्य धाराम् अमृतस्य पन्थाम् इति आह यथा यजुरिति यथा यजुः एव एतत् पावमानेन त्वा स्तोमेन इति। నమో నమః. జయ పద్మపలాసాక్షి జయత్వం శ్రీపతిప్రియే జయ మాతః మహాలక్ష్మీ సంసారార్ణవతారిణి. అమ్మా, మీకు జయం శుభం కలుగుగాక. అందమైనటువంటి విశాలమైన తామరరేకుల వంటి కన్నులతో విశ్వానికి సుఖాన్ని శుభాన్ని ప్రసాదించేటువంటి మాతృమూర్తి శ్రీపతి ప్రియురాల మహాలక్ష్మీ మాతృదేవి మీకు నమస్సుమాంజలులు. మీ యొక్క అనుగ్రహ విశేషం చేత ఈ సంసారమనేటువంటి సముద్రం నుంచి మమ్మలను రక్షించేటువంటి దివ్యమూర్తి మీకు శుభం నమస్సుమాంజలులంటూ ప్రార్థిస్తూ ఉండగా అదిగో కైంకర్య పరులు చక్కగా అద్భుతమైనటువంటి వధూవర పూజాత్మకమైన విశేషంతో అమ్మవారిని అర్చించి స్వామివారికి చక్కగా స్వర్ణ యజ్ఞోపవీతాది విశేషాలతో స్వామివారిని సేవించి చక్కనైనటువంటి ప్రవర విశేషాదుల చేత అమ్మవారికి సంబంధించినటువంటి అన్నీ ఆగమపూర్వకమైనటువంటి ఆ మర్యాదలను చెల్లిస్తున్నటువంటి వారై అనేక విధాలుగా ఆమె యొక్క ఆశీస్సులను అనుగ్రహాన్ని సాధించినటువంటి పెద్దలు అందించినటువంటి ఆగమ విధానంతో అదిగో మాతృమూర్తిని అర్చిస్తూ ఉన్నారు. వేదమంత్రయుతంగా సాగుతున్నటువంటి దివ్య కళ్యాణంలో అదిగో స్వామివారు అద్భుతమైన అత్యంత స్వచ్ఛమైన ఎర్రనైనటువంటి ఆ పుష్ప గుచ్ఛాల చేత అలంకరించబడినటువంటి గజపుష్పమాలా విశేషాలను ధరించినటువంటి వారై వధూవరులు ఇరువురు కూడా పరస్పరము హృదయంతో పుష్పహార బంధంతో ఒకరిని ఒకరు చక్కగా గౌరవించుకుంటూ ఒకరి హృదయంలో మరొకరు చక్కగా స్థానాన్ని సాధించుకున్నవారై తపఫలితంగా స్వామి చేసినటువంటి తపఫలితంగా తనలోని మంత్రశక్తిని ఆవిర్భవింపజేసి ఆమెలోనున్నటువంటి ప్రేమ భావ విశేషం చేత తాను చక్కగా అనుసరించబడుతూ అమ్మవారు అందించేటువంటి చక్కని సేవా విశేషాలతో కూడిన ఆ ప్రేమరస భావాలను స్వీకరిస్తున్నటువంటి వారై స్వర్ణ సింహాసనస్థుడిగా ప్రకాశిస్తూ అదిగో చక్కగా స్వీకరిస్తూ ఉన్నారు అన్ని విధాలైనటువంటి సేవా విశేషాలను. ఇందిరారమణ గోవింద దధాతి బృహద్రథంతరయోరితి బృహత్ రథంతరయోః త్వా స్తోమేన ఇతి ఆహ ఓజః ఏవ అస్మిన్ ఏతేన దధాతి అగ్నేః త్వా మాత్రయా ఇతి ఆహ ఆత్మానం ఏవ అస్మిన్ ఏతేన దధాతి ఋత్విజః పరీతి ఆహుః యావంతః ఏవ ఋత్విజః తే ఏనం భిషజ్యంతి బ్రహ్మణः హస్తం అన్వారభ్యేత్యను ఆరభ్య పరీతి ఆహుః ఏకధేత్యేకధా ఏవ యజమానే ఆయుః దధతి యత్ ఏవ తస్య తత్ హిరణ్యాత్ ఘృతం నిరితి పిబతి ఆయుః why ఘృతం అమృతం హిరణ్యం అమృతాత్ ఏవ ఆయుః నిరితి పిబతి శతమానమితి శతమానం భవతి శతాయురితి శత ఆయుః పురుషः శతేంద్రియ ఇతి శత ఇంద్రియः ఆయుషి ఏవ ఇంద్రియే ప్రతీతి తిష్టతి అథో ఇతి ఖలు యావతీః సమాఆహ ఏష్యన్ మన్యేత తావన్మానమితి తావత్ మానం స్యాత్ సమృద్ధ్య ఇతి సమృద్ధ్యై ఇమం అగ్నే ఆయుషే వర్చసే కృధి ఇతి ఆహ ఆయుః ఏవ అస్మిన్ వర్చః దధాతి విశ్వే దేవాः జరదష్టిరితి జరత్ అష్టిః యథా असत् इति आह जरदष्टिमिति जरत् अष्टिम् एव एनं करोति अग्निः आयुष्मान् इति हस्तं गृह्णाति एते वै देवाः आयुष्मन्तः ते एव अस्मिन् आयुः दधति सर्वम् आयुः एति। प्रजापतिरिति प्रजापतिः वरुणाय अश्वम् अनयत् सः स्वां देवताम् आर्च्छत् सः परीति अदीर्यत सः एतं वारुणं चतुष्कपालमिति चतुः कपालम् अपश्यत् तं निरिति अवपत् ततः वै सः वरुणपाशादिति वरुणपाशात् अमुच्यत वरुणः वै एतं गृह्णाति यः अश्वम् प्रतिगृह्णातीति प्रतिगृह्णाति यावतः अश्वान् प्रतिगृह्णीयादिति प्रतिगृह्णीयात् तावतः वारुणान् चतुष्कपालानिति चतुः कपालान् निरिति वपेत् वरुणम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं वरुणपाशादिति वरुणपाशात् मुञ्चति चतुष्कपाला इति चतुः कपालाः भवन्ति चतुष्पादिति चतुः पात् हि अश्वः। समृद्ध्या इति समृद्ध्यै एकम् अतिरिक्तमित्यतिरिक्तं निरति वपेत् यम् एव प्रतिग्राहीति प्रतिग्राही भवति यं वा न अध्येतीत्यधीयेति तस्मात् एव वरुणपाशादिति वरुणपाशात् मुच्यते यदि अपरं प्रतिग्राहीति प्रतिग्राही स्यात् सौर्यम् एककपालमित्येककपालम् अनुनिरिति वपेत् अमुम् एव आदित्यम् उच्चारमित्युच्चारं कुरुते अपः अवभृथमित्यवभृथम् अवेति एति अप्स्वित्यपुस् वै वरुणः साक्षादिति सा अक्षात् एव वरुणम् अवेति यजते अपो नप्त्रीयमित्यपः नप्त्रीयं चरुं पुनः एत्येत्य इत्यानिरिति वपेत् अप्सु योनिरित्यप्सु योनिः वै अश्वः स्वाम् एव एनं योनिं गमयति सः एनं शान्तः उपेति तिष्ठते। या वाम् इन्द्रा वरुणेति इन्द्रा वरुणा यतव्या तनूः तया इमम् अगंहसः मुञ्चतं या वाम् इन्द्रा वरुणेति इन्द्रा वरुणा सहस्या रक्षस्या तेजस्या तनूः तया इमम् अगंहः मुञ्चतं यः वाम् इन्द्रा वरुणाविति इन्द्रा वरुणौ अग्नौ सामः तं वाम् एतेन अवेति यजे यः वाम् इन्द्रा वरुणेति इन्द्रा वरुणा द्विपात्स्विति द्विपात् सु पशुषु चतुष्पात्स्विति चतुष्पात् सु गोष्ठ इति गोस्थे गृहेषु अप्स्वित्यपुसु ओषधीषु वनस्पतिषु स्रामः तं वाम् एतेन अवेति यजे इन्द्रः वै एतस्य इन्द्रियेण अपेति क्रामति वरुणः एनं वरुणपाशेनेति वरुणपाशेन गृह्णाति यः पाप्मना गृहीतः भवति यः पाप्मना गृहीतः स्यात् तस्मै एताम् ऐन्द्रा वरुणीमित्यै इन्द्रा वरुणीं पयस्यां निरिति वपेत् इन्द्रः एव अस्मिन् इन्द्रियं दधाति वरुणः एनं वरुणपाशादिति वरुणपाशादिति वरुणपाशात् मुञ्चति पयस्या भवति पयः हि वै एतस्मात् अपक्रामतीत्यपक्रामति अथ एषः पाप्मना गृहीतः यत् पयस्या भवति पयः एव अस्मिन् तया दधाति पयस्यायाम् पुरोडाशम् अवेति दधाति आत्मन्वन्तमित्या आत्मन्वन्तम् एव एनं करोति अथो इति आयतनवन्तमित्यायतनवन्तम् एव चतुर्धेति चतुर्धा वीति ऊहति दिक्षु एव प्रतीति तिष्ठति पुनः समिति ऊहति दिग्भ्य इति दिग्भ्यः एव अस्मै भेषजं करोति समूह्येति समूह्य अवेति द्यति यथा आविद्धमित्या विद्धं निष्कृन्ततीति निःकृन्तति तादृक् एव तत् यः वा इन्द्रावरुणाविति इन्द्रावरुणौ अग्नौ स्रामः तं वाम् एतेन अवेति यजे इति आह दुरिष्ट्या इति दुः इष्ट्याः एव एनं पाति यः वाम् इन्द्रावरुणेति इन्द्रावरुणा द्विपात्स्विति द्विपात् सु पशुषु स्रामः तं वाम् एतेन अवेति यजे इति आह एतावतीः वै आपः ओषधयः वनस्पतयः प्रजा इति प्राजाः पशवः उपजीवनीया इत्युपजीवनीया आहाताः एव अस्मै वरुणपाशादिति वरुणपाशात् मुञ्चति। सः प्रत्नवदिति प्रत्नावत् नीति काव्या इन्द्रं वः विश्वतः परीति इन्द्रं नरः त्वं नः सोम विश्वतः रक्षा राजन् अघायत इत्यघायतः नारिष्येत् त्वावत इति त्वावतः सखा आया ते धामानि दिवि या पृथिव्यां या पर्वतेषु ओषधीषु अप्स्वित्यपुसु तेभिः नः विश्वैः सुमना इति सुमना आह अहेडन् राजन् सोमा प्रतीति हव्या गृभाय। अग्निशोमेत्यग्नि सोम स वेदसेति स वेदसा सहूति इति स हूति वनतं गिरः समिति देवत्रेति देवत्र बभूवथुः युवम्। एतानि दिवि रोचनानि अग्निः च सोम सक्रतु इति स क्रतु अधत्तम् युवं सिन्धून् अभिशस्तेरित्यभिशस्तेः अवद्यात् अग्निशोमावित्यग्नि सोमौ अमुञ्चतं गृभीतान् अग्निशोमावित्यग्नि सोमौ इमं स्विति मे शृणुतं वृषणा आहवम् प्रतीति सूक्तानीति सु उक्तानि हर्यतं भवतं दाशुषे मयः एति अन्यं दिवः मातरिश्वा जभार अमथ्नात् अन्यं परीति शेनः अद्रेः अग्निशोमेत्यग्नि सोमा ब्रह्मणा वावृधाना उरुं यज्ञाय चक्रथुः लोकम् अग्निशोमेत्यग्नि सोमा हविषः प्रस्थितस्येति प्रस्थितस्य वीतं हर्यतं वृषणा आजुषेथां सुशर्माणेति सुशर्माणा स्वभसेति सु अवसा हि भूतम् अथ धत्तं यजमानाय शंयोः एति प्यायस्वा समिति ते गणानां त्वा गणपतिमिति गणपतिं हवामहे कविं कवीनाम् उपमश्रवस्तममित्युपमश्रवः तमं ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणा ब्रह्मणः पते एति नः शृण्वन् ऊतिभिरित्यूतिभिः सीदा सादनं सह इत जनेन सह विशा सह जन्मना सह पुत्रैः वाजं भरते धना नृभिरिति नृभिः देवानां यः पितरम् आविवासतीत्या आविवासति। श्रद्धामना इति श्रद्धामनाः हविषा ब्रह्मणः पतिं सह सुष्टुभेति सुस्तुभा सह ऋक्वता गणेन बलं रुरोज फलिगं रवेण बृहस्पतिः उस्रिया आह हव्यसोद इति हव्यासोदः खनिक्रदत् वावशतीः उदिति आजत् मरुतः यत् ह वः दिवः या वः शर्म अर्यमा एति याति वृषभः तु विश्वान् दाता वसूनां पुरुहूत इति पुरुहूतः अर्हन् सहस्राक्ष इति सहस्राक्षः गोत्रभिदिति गोत्राभित् वज्रबाहुरिति वज्रबाहुः अस्मासु देवः द्रविणं दधातु ये ते अर्यमन् बहवः देवयाना इति देवयानाः पन्थानः राजन् दिवः आचरन्तीत्या आचरन्ति तेभिः नः देवामही शर्म यच्छ शं नः एधि द्विपद इति द्विपदे एषं चतुष्पद इति चतुः पदे ए बुद्धात् अग्रम् अङ्गिरोभिरित्यङ्गिरहाभिः गृणानः वीति पर्वतस्य दृगंहितानि ऐरत् रुजत् रोधागंसि कृत्रिमाणि एषा अं सोमस्याता मदे इन्द्रः चकार बुद्धात् अग्रेण वीति मिमाय मानैः वज्रेणाखानि अतृणत् नदीनां वृथा असृजत् पथिभिरिति पथिभिः दीर्घयाथैरिति दीर्घयाथैः सोमस्याता मदे इन्द्रः चकार प्रेतीयः यज्ञे विद्वान् अस्य बन्धुं विश्वानि देवः जनिमा विभक्ति ब्रह्म ब्रह्मणः उदिति जभार मध्यात् नीचा उच्चा स्वधयेति स्वधया अभिप्रेति तस्थौ महान् मही इति अस्तभायत् वीति जातः द्यां सद्मा पार्थिवं च रजः सह बुद्धात् आष्ट जनुषा अभीति अग्रं बृहस्पतिः देवता यस्य सम्राटिति सम्राट् बुद्धात्। ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। सरसिजमुखी सारस नयने। नयने सरसिजमुखी सारसनयने सफलमनोरथ साधन शुभदे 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 सरसिजमुखी सारसनयने। हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी सुरुचिरमङ्गल सुखस्वरूपिणी हरिवक्षस्थल स्थिरनिवासिनी सुरुचिरमङ्गल सुखस्वरूपिणी सरसिजमुखी सारसनयने सफलमनोरथ साधन शुभदे सरसिजमुखी सारसनयने। भवभयभञ्जनी भक्तजनावनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भुवि परदेवते भुवि परदेवते सुविमलचरिते भुवि परदेवते सुविमलचरिते भुवि परदेवते सुविमलचरिते भुवि परदेवते सुविमलचरिते भवनुत सद्गुणे पाहि नारायणी भुवि परदेवते सुविमलचरिते भवनुत सद्गुणे पाहि नारायणी सरसिजमुखी सारसनयने सफलमनोरथ साधन शुभदे सरसिजमुखी सारसनयने। Thank you. देवाः मनुष्याः पितरः ते अन्यतः आसन् असुराः रक्षागुंसि पिशाचाः ते अन्यतः तेषां देवानाम् उतायत् अल्पं लोहितम् अकुर्वन् तत् रक्षागुंसि रात्रिभिरिति रात्रिभिः असुभ्नान् तान् शुद्धान् मृतान् अभिवीति औच्छत् ते देवाः अविदुः यः वै नः अयं म्रियते रक्षागुंसि वै इमं घ्नन्ति इति ते रक्षागुंसि उपेति अमन्त्रयन्त तानि अब्रुवन् वरं वृणामहै यत् असुरान् जयाम तत् नः सः असत् इति ततः वै देवाः असुरान् अजयन् ते असुरान् जित्वा रक्षागुंसि अपेति अनुदन्त तानि रक्षागुंसि अनृतम् अकर्त इति अन्तं देवान् अग्नौ अनाथन्त ते अग्नये प्रवत इति प्रवते पुरोडाशम् अष्टाकपालमित्यष्टाकपालं निरिति अवपन् अग्नये विबाधवत इति विबाधवते अग्नये प्रतीकवत इति प्रतीकावते यत् अग्नये प्रवत इति प्रवते निरवपन्निति अवपन् यानि एव पुरस्तात् रक्षागुंसि आसन् तानि तेन प्रेति अनुदन्त यत् अग्नये विबाधवत इति विबाधवते यानि एव अभितः रक्षागुंसि आसन् तानि तेन वीति अबाधन्त यत् अग्नये प्रतीकवत इति प्रतीकावते यानि एव पश्चात् रक्षागुंसि आसन् तानि तेन अपेति अनुदन्त ततः देवाः अभवन् परेति असुराः यः भ्रातृव्यवानिति भ्रातृव्यवान् स्यात् सः स्पर्धमानः एतया इष्ट्या यजेत अग्नये प्रवत इति प्रवते पुरोडाशम् अष्टाकपालमित्यष्टाकपालं निरिति वपेत् अग्नये विबाधवत इति विबाधवते अग्नये प्रतीकवत इति प्रतीकावते यत् अग्नये प्रवत इति प्रवते निर्वपतीति निः वपति यः एव अस्मात् श्रेयान् भ्रातृव्यः। ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवेशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा।